प्रतीयता तथा कृपा विधीयता प्रमाणिकाष्टतत्त्वय जपत्यधीत्ययः पुमत् भवेत् स नन्दनन्दने भवे भवे सुभक्तिमान् भवे भवे बोलो कृष्ण कन्हैया राधा कृष्ण भगवान की लोग मीठू मोठू करायવું હવે આરતી કરો ગોવર્ધન ચલો કંજરી આંગળીએ હવે કંજરી આંગળીએ ઇન્દ્રનો ગર્વ ઉતાર્યું ઇન્દ્રનો ગર્વ ઉતાર્યું ભગલા ગિરિધારી ઓમ જય કાના કાના सदा संतं जयाविने भवं भवानि चैतन्यमामि मंगलं भगवान् विष्णु मंगलं गरुडध्वज मंगलं पुण्डरीकाक्ष मंगलाय नमोहरि सर्वमंगलं माङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते जगदाश्रयं गृह्णामि आराधितं समर्पयामि नमः देववन्दनं नाम सुवादि तिरुपति त्वमेव माता पिता त्वमेव बन्धुः त्वमेव विद्याधरी त्वमेव सर्वं मधुरदेवाचार्य वाचामदेवयैवा बुद्ध्यात्मना वा प्रत्यय स्वभावा करोमि यद्यक्षतं परश्रीनारायणायति समर्पयामि करचरणकृतं वा कायजं वा शिवलिङ्गं वा मांसं वा प्रातर्विहितं वा कर्मे तत्समर्थं जय जय करुणात्रि श्रीमहादेव शम्भो आत्मजीवा देववंदन पब्लिक ने श्रोता ओम यने यन्मय गणपति वासामि धर्माणि कर्माण्यसन्मते जनाकं महिमानः सचन्त जगत्पूर्वे सद्याः सन्ति देवा